ओम श्री मंगल स्तोत्रम। प्रिय भक्तों, आज हम आपके लिए एक दिव्य और महाशक्तिशाली मंत्र लाए हैं जो सभी 33 कोटि देवताओं के आशीर्वाद का आवाहन करता है। मंगल स्तोत्र एक प्राचीन और पवित्र महामंत्र माना गया है जो ब्रह्मांड की ब्रह्मांडीय ऊर्जा के साथ में उठा हुआ है। कई लोग ऐसा मानते हैं कि हमारे सनातन धर्म में 33 करोड़ देवता होते हैं, लेकिन वास्तव में 33 कोटि देवता हैं। कोटि शब्द का अर्थ प्रकार या श्रेणी से किया गया है। वेदों के अनुसार इन 33 देवताओं में 12 तो आदित्य हैं, 11 रुद्र हैं और 8 अष्टवसु शामिल हैं तथा साथ ही 2 अश्विनी कुमार हैं। वे दिव्य ऊर्जाएं हैं जो ब्रह्मांड को नियंत्रित करती हैं। मंगल स्तोत्र हमारे मन, शरीर और आत्मा को दैवीय शक्तियों के साथ में भर देता है, सुख समृद्धि सुरक्षा और शांति लाता है। इस पावन स्तोत्र का प्रतिदिन जाप या पाठ श्रवण करने से सभी नकारात्मक ऊर्जाएं दूर होती हैं और आपका जीवन दैवीय कृपा से भर जाता है। 33 कोटि देवताओं की दिव्य ऊर्जाएं आपके जीवन को स्वस्थ, अपार धन धान्य और खुशियों से भर देती हैं। इसी कामना के साथ में अब आइए इस पावन स्तोत्र को श्रद्धा और भक्ति के साथ में श्रवण करते हैं। ओम श्री गणेशाय नमः। मंगल स्तोत्रम। गणाधिपो भानु शशिधरा सुतो बुधो गुरुर्भार्गव सूर्यनंदनाः राहुश्च केतुश्च परं नवग्रहाः कुर्वन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुतासनः त्रिविक्रमो भानुसखश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारणाः कुर्वन्तु वः पूर्णमनोरथं सदा। नलो ददीचिः सगरः पुरूरवः शाकुन्तलेयो भरतो धनञ्जयः रामत्रयं वैन्यवली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनुर्मरीचिर्भृगुदक्ष नारदाः पाराशरो व्यास वसिष्ठ भार्गवाः वाल्मीकि कुम्भोद्भव गर्ग गौतमाः कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितेश्च रुक्मणी कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा। गंगा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रवती च नर्मदा सा चन्द्रभागा वरुणात्मसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुंगप्रभासो गुरुचरणसरोज
गुरुचक्रपुष्करं गया विमुक्तावदरीवटेश्वरः केदारपम्पा सरसश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा शङ्खश्च दूर्वासितपत्रचामरं मणिप्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भः सुहृतोतासनः कुर्वन्तु वः पूर्णमनोरथं सदा प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले चन्द्रपाभिषेचने धर्मार्थकामा यजयाय भासिता व्यासेन कुर्यात्तु मनोरथं हि तत् गणाधिपो भानुशशीधरासुतो बुधो गुरुर्भार्गवसूर्यनन्दनाः राहोश्च केतुश्च परं नवग्रहाः कुर्वन्तु वः पूर्णमनोरथं सदा उपेन्द्र इन्द्रो वरुणो हुतासनस्त्रिविक्रमो भानुसखश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारणाः कुर्वन्तु वः पूर्णमनोरथं सदा नलो ददीचिः सगरः पुरूरवा शाकुन्तलेयो भरतो धनञ्जयः रामत्रयं वैन्यवली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा मनुर्मरीचिर्भृगुदक्षनारदाः पाराशरो व्यासवसिष्ठभार्गवाः वाल्मीकिकुम्भोद्भवगर्गगौतमाः कुर्वन्तु वः पूर्णमनोरथं सदा रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितेश्च रुक्मणी कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रवती च नर्मदा सा चन्द्रभागा वरुणात्मसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्तावदरीवटेश्वरः केदारपम्पा सरसश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा शङ्खश्च दूर्वासितपत्रचामरं मणिप्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भः सुहृतोतासनः कुर्वन्तु वः पूर्णमनोरथं सदा प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले चन्द्रपाभिषेचने धर्मार्थकामा यजयाय भासिता
भासिता व्यासीनि कुर्यात्तु मनोरथं हि तत् गणाधिपो भानुशशीधरासुतो बुधो गुरुर्भार्गवसूर्यनन्दनाः राहुश्च केतुश्च परं नवग्रहाः कुर्वन्तु वः पूर्णमनोरथं सदा उपेन्द्र इन्द्रो वरुणो हुतासनस्त्रिविक्रमो भानुसखश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारणाः कुर्वन्तु वः पूर्णमनोरथं सदा नलो ददीचिः सगरः पुरूरवा शाकुन्तलेयो भरतो धनञ्जयः रामत्रयं वैन्यवली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा मनुर्मरीचिर्भृगुदक्षनारदाः पाराशरो व्यासवसिष्ठभार्गवाः वाल्मीकिकुम्भोद्भवगर्गगौतमाः कुर्वन्तु वः पूर्णमनोरथं सदा रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितेश्च रुक्मणी कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रवती च नर्मदा सा चन्द्रभागा वरुणात्मसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्तावदरीवटेश्वरः केदारपम्पा सरसश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा शङ्खश्च दूर्वासितपत्रचामरं मणिप्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भः सुहृतो हुतासनः कुर्वन्तु वः पूर्णमनोरथं सदा प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले चन्द्रपाभिषेचने धर्मार्थकामा यजयाय भासिता व्यासीनि कुर्यात्तु मनोरथं हि तत् गणाधिपो भानुशशीधरासुतो बुधो गुरुर्भार्गवसूर्यनन्दनाः राहुश्च केतुश्च परं नवग्रहाः कुर्वन्तु वः पूर्णमनोरथं सदा उपेन्द्र इन्द्रो वरुणो हुतासनस्त्रिविक्रमो भानुसखश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारणाः कुर्वन्तु वः पूर्णमनोरथं सदा नलो ददीचिः सगरः पुरूरवा
शाकुन्तलेयो भरतो धनञ्जयः रामत्रयं वैन्यवली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा मनुर्मरीचिर्भृगुदक्षनारदाः पाराशरो व्यासवसिष्ठभार्गवाः वाल्मीकिकुम्भोद्भवगर्गगौतमाः कुर्वन्तु वः पूर्णमनोरथं सदा रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितेश्च रुक्मणी कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रवती च नर्मदा सा चन्द्रभागा वरुणात्मसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्तावदरीवटेश्वरः केदारपम्पा सरसश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा शङ्खश्च दूर्वासितपत्रचामरं मणिप्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भः सुहृतोतासनः कुर्वन्तु वः पूर्णमनोरथं सदा प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले च नृपाभिषेचने धर्मार्थकामा यजयाय भासिता व्यासेन कुर्यात्तु मनोरथं हि तत् गणाधिपो भानुशशीधरसुतो बुधो गुरुर्भार्गवसूर्यनन्दनाः राहुश्च केतुश्च परं नवग्रहाः कुर्वन्तु वः पूर्णमनोरथं सदा उपेन्द्र इन्द्रो वरुणो हुतासनस्त्रिविक्रमो भानुसखश्चतुर्भुजः गन्धर्वयक्षो रगसिद्धचारणाः कुर्वन्तु वः पूर्णमनोरथं सदा नलो ददीचिः सगरः पुरूरवा शाकुन्तलेयो भरतो धनञ्जयः रामत्रयं वैन्यवली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा मनुर्मरीचिर्भृगुदक्षनारदाः पाराशरो व्यासवसिष्ठभार्गवाः वाल्मीकिकुम्भोद्भवगर्गगौतमाः कुर्वन्तु वः पूर्णमनोरथं सदा रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितेश्च रुक्मणी कूर्मो गजेन्द्रः सचराचराधरः
कुर्वन्तु वः पूर्णमनोरथं सदा। गंगा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रवती च नर्मदा। सा चन्द्रभागा वरुणात्मसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्तावदरीवटेश्वरः। केदारपम्पा सरसश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्च दूर्वासितपत्रचामरं मणिप्रदीपो वररत्नकाञ्चनं। सम्पूर्णकुम्भः सुहृतोतासनः कुर्वन्तु वः पूर्णमनोरथं सदा। प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले च नृपाभिषेचने धर्मार्थकामा यजयाय भासिता व्यासेन कुर्यात्तु मनोरथं हि तत्। गणाधिपो भानुशशीधरा सुतो बुधो गुरुर्भार्गवसूर्यनन्दनाः। राहुश्च केतुश्च परं नवग्रहाः कुर्वन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुतासनस्त्रिविक्रमो भानुसखश्चतुर्भुजः। गन्धर्वयक्षोरगसिद्धचारणाः कुर्वन्तु वः पूर्णमनोरथं सदा। नलो ददीचिः सगरः पुरूरवा शाकुन्तलेयो भरतो धनञ्जयः। रामत्रयं वैन्यवली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनुर्मरीचिर्भृगुदक्षनारदाः पाराशरो व्यासवसिष्ठभार्गवाः। वाल्मीकिकुम्भोद्भवगर्गगौतमाः कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितेश्च रुक्मणी। कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा। गंगा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रवती च नर्मदा। सा चन्द्रभागा वरुणात्मसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्तावदरीवटेश्वरः। केदारपम्पा सरसश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्च दूर्वासितपत्रचामरं मणिप्रदीपो
प्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भः सुहृतोतासनः कुर्वन्तु वः पूर्णमनोरथं सदा। प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले चन्द्रपाभिषेचने धर्मार्थकामा यजयाय भासिता व्यासेन कुर्यात्तु मनोरथं हि तत्। गणाधिपो भानुशशीधरासुतो बुधो गुरुर्भार्गवसूर्यनन्दनाः राहोश्च केतुश्च परं नवग्रहाः कुर्वन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुतासनस्त्रिविक्रमो भानुसखश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारणाः कुर्वन्तु वः पूर्णमनोरथं सदा। नलो ददीचिः सगरः पुरूरवा शाकुन्तलेयो भरतो धनञ्जयः रामत्रयं वैन्यवली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनुर्मरीचिर्भृगुदक्षनारदाः पाराशरो व्यासवसिष्ठभार्गवाः वाल्मीकिकुम्भोद्भवगर्गगौतमाः कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितेश्च रुक्मणी कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा। गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रवती च नर्मदा सा चन्द्रभागा वरुणात्मसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्तावदरीवटेश्वरः केदारपम्पा सरसश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्च दूर्वासितपत्रचामरं मणिप्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भः सुहृतोतासनः कुर्वन्तु वः पूर्णमनोरथं सदा। प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले चन्द्रपाभिषेचने धर्मार्थकामा यजयाय भासिता व्यासेन कुर्यात्तु मनोरथं हि तत्। गणाधिपो भानुशशीधरासुतो बुधो गुरुर्भार्गवसूर्यनन्दनाः राहोश्च केतुश्च परं नवग्रहाः कुर्वन्तु
वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुतासनस्त्रिविक्रमो भानुसखश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारणाः कुर्वन्तु वः पूर्णमनोरथं सदा। नलो ददीचिः सगरः पुरूरवा शाकुन्तलेयो भरतो धनञ्जयः रामत्रयं वैन्यवली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनुर्मरीचिर्भृगुदक्ष नारदाः पाराशरो व्यासवसिष्ठभार्गवाः वाल्मीकिकुम्भोद्भवगर्गगौतमाः कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितेश्च रुक्मणी कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा। गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रवती च नर्मदा सा चन्द्रभागा वरुणात्मसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्तावदरीवटेश्वरः केदारपम्पा सरसश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्च दूर्वासितपत्रचामरं मणिप्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भः सुहृतो हुतासनः कुर्वन्तु वः पूर्णमनोरथं सदा। प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले चन्द्रपाभिषेचने धर्मार्थकामा यजयाय भासिता व्यासेन कुर्यात्तु मनोरथं हि तत्। गणाधिपो भानुशशीधरसुतो बुधो गुरुर्भार्गवसूर्यनन्दनाः राहुश्च केतुश्च परं नवग्रहाः कुर्वन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुतासनस्त्रिविक्रमो भानुसखश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारणाः कुर्वन्तु वः पूर्णमनोरथं सदा। नलो ददीचिः सगरः पुरूरवा शाकुन्तलेयो भरतो धनञ्जयः रामत्रयं वैन्यवली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनुर्मरीचिर्भृगुदक्ष नारदाः पाराशरो
कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितेश्च रुक्मणी कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा। गंगा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रवती च नर्मदा सा चन्द्रभागा वरुणात्मसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्तावदरीवटेश्वरः केदारपम्पा सरसश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्च दूर्वासितपत्रचामरं मणिप्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भः सुहृतोतासनः कुर्वन्तु वः पूर्णमनोरथं सदा। प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले चन्द्रपाभिषेचने धर्मार्थकामा यजयाय भासिता व्यासीनि कुर्यात्तु मनोरथं हि तत्। गणाधिपो भानुशशीधरासुतो बुधो गुरुर्भार्गवसूर्यनन्दनाः राहुश्च केतुश्च परं नवग्रहाः कुर्वन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुतासनस्त्रिविक्रमो भानुसखश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारणाः कुर्वन्तु वः पूर्णमनोरथं सदा। नलो ददीचिः सगरः पुरूरवा शाकुन्तलेयो भरतो धनञ्जयः रामत्रयं वैन्यवली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनुर्मरीचिर्भृगुदक्षनारदाः पाराशरो व्यासवसिष्ठभार्गवाः वाल्मीकिकुम्भोद्भवगर्गगौतमाः कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितेश्च रुक्मणी कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा। गंगा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रवती च नर्मदा सा चन्द्रभागा वरुणात्मसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभासो गुरुचक्रपुष्करं
गया विमुक्तावदरीवटेश्वरः केदार पंपा सरसश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा शङ्खश्च दूर्वासितपत्रचामरं मणिप्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भः सुहृतोतासनः कुर्वन्तु वः पूर्णमनोरथं सदा प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले चन्द्रपाभिषेचने धर्मार्थकामा यजयाय भासिता व्यासेन कुर्यात्तु मनोरथं हि तत् गणाधिपो भानुशशीधरासुतो बुधो गुरुर्भार्गवसूर्यनन्दनाः राहुश्च केतुश्च परं नवग्रहाः कुर्वन्तु वः पूर्णमनोरथं सदा उपेन्द्र इन्द्रो वरुणो हुतासनस्त्रिविक्रमो भानुसखश्चतुर्भुजः गन्धर्वयक्षो रगसिद्धचारणाः कुर्वन्तु वः पूर्णमनोरथं सदा नलो ददीचिः सगरः पुरूरवा शाकुन्तलेयो भरतो धनञ्जयः रामत्रयं वैन्यवली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा मनुर्मरीचिर्भृगुदक्षनारदाः पाराशरो व्यासवसिष्ठभार्गवाः वाल्मीकिकुम्भोद्भवगर्गगौतमाः कुर्वन्तु वः पूर्णमनोरथं सदा रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितेश्च रुक्मणी कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रवती च नर्मदा सा चन्द्रभागा वरुणात्मसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्तावदरीवटेश्वरः केदार पंपा सरसश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा शङ्खश्च दूर्वासितपत्रचामरं मणिप्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भः सुहृतोतासनः कुर्वन्तु वः पूर्णमनोरथं सदा प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले चन्द्रपाभिषेचने धर्मार्थकामा यजयाय भासिता व्यासेन
कुर्यात्तु मनोरथं हि तत् गणाधिपो भानुशशीधरासुतो बुधो गुरुर्भार्गवसूर्यनन्दनाः राहुश्च केतुश्च परं नवग्रहाः कुर्वन्तु वः पूर्णमनोरथं सदा उपेन्द्र इन्द्रो वरुणो हुतासनस्त्रिविक्रमो भानुसखश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारिणाः कुर्वन्तु वः पूर्णमनोरथं सदा नलो ददीचिः सगरः पुरुरवा शाकुन्तलेयो भरतो धनञ्जयः रामत्रयं वैन्यवली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा मनुर्मरीचिर्भृगुदक्षनारदाः पाराशरो व्यासवसिष्ठभार्गवाः वाल्मीकिकुम्भोद्भवगर्गगौतमाः कुर्वन्तु वः पूर्णमनोरथं सदा रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितेश्च रुक्मणी कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रवती च नर्मदा सा चन्द्रभागा वरुणात्मसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्तावदरीवटेश्वरः केदारपम्पा सरसश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा शङ्खश्च दूर्वासितपत्रचामरं मणिप्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भः सुहृतोतासनः कुर्वन्तु वः पूर्णमनोरथं सदा प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले च नृपाभिषेचने धर्मार्थकामा यजयाय भासिता व्यासेन कुर्यात्तु मनोरथं हि तत् गणाधिपो भानुशशीधरासुतो बुधो गुरुर्भार्गवसूर्यनन्दनाः राहुश्च केतुश्च परं नवग्रहाः कुर्वन्तु वः पूर्णमनोरथं सदा उपेन्द्र इन्द्रो वरुणो हुतासनस्त्रिविक्रमो भानुसखश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारिणाः कुर्वन्तु वः पूर्णमनोरथं सदा नलो ददीचिः सगरः पुरुरवा शाकुन्तलेयो
रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितेश्च रुक्मणी कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा गंगा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रवती च नर्मदा सा चन्द्रभागा वरुणात्मसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्तावदरीवटेश्वरः केदारपम्पा सरसश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा शङ्खश्च दूर्वासितपत्रचामरं मणिप्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भः सुहृतोतासनः कुर्वन्तु वः पूर्णमनोरथं सदा प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले चन्द्रपाभिषेचने धर्मार्थकामा यजयाय भासिता व्यासेन कुर्यात्तु मनोरथं हि तत् गणाधिपो भानुशशीधरा सुतो बुधो गुरुर्भार्गवसूर्यनन्दनाः राहुश्च केतुश्च परं नवग्रहाः कुर्वन्तु वः पूर्णमनोरथं सदा उपेन्द्र इन्द्रो वरुणो हुतासनस्त्रिविक्रमो भानुसखश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारणाः कुर्वन्तु वः पूर्णमनोरथं सदा नलो ददीचिः सगरः पुरूरवा शाकुन्तलेयो भरतो धनञ्जयः रामत्रयं वैन्यवली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा मनुर्मरीचिर्भृगुदक्षनारदाः पाराशरो व्यासवसिष्ठभार्गवाः वाल्मीकिकुम्भोद्भवगर्गगौतमाः कुर्वन्तु वः पूर्णमनोरथं सदा रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितेश्च रुक्मणी कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा गंगा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रवती च नर्मदा सा चन्द्रभागा वरुणात्मसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्तावदरीवटेश्वरः
केदार पंपा सरसश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा शङ्खश्च दूर्वासितपत्रचामरं मणिप्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भः सुहृतोतासनः कुर्वन्तु वः पूर्णमनोरथं सदा प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले चन्द्रपाभिषेचने धर्मार्थकामा यजयाय भासिता व्यासेन कुर्यात्तु मनोरथं हि तत् गणाधिपो भानुशशीधरासुतो बुधो गुरुर्भार्गवसूर्यनन्दनाः राहोश्च केतुश्च परं नवग्रहाः कुर्वन्तु वः पूर्णमनोरथं सदा उपेन्द्र इन्द्रो वरुणो हुतासनस्त्रिविक्रमो भानुसखश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारिणाः कुर्वन्तु वः पूर्णमनोरथं सदा नलो ददीचिः सगरः पुरूरवा शाकुन्तलेयो भरतो धनञ्जयः रामत्रयं वैन्यवली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा मनुर्मरीचिर्भृगुदक्षनारदाः पाराशरो व्यासवसिष्ठभार्गवाः वाल्मीकिकुम्भोद्भवगर्गगौतमाः कुर्वन्तु वः पूर्णमनोरथं सदा रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितेश्च रुक्मणी कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रवती च नर्मदा सा चन्द्रभागा वरुणात्मसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्तावदरीवटेश्वरः केदारपम्पा सरसश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा शङ्खश्च दूर्वासितपत्रचामरं मणिप्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भः सुहृतोतासनः कुर्वन्तु वः पूर्णमनोरथं सदा प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले चन्द्रपाभिषेचने धर्मार्थकामा यजयाय भासिता व्यासेन कुर्यात्तु मनोरथं हि तत्
इति श्रीव्यासकृतं मङ्गलस्तोत्रम्।